संशयः उदीर्ण सर्वशचक्षु अनीश शाश्वत स्थिरः भूषयो भूषणो बुद्धिः शोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिनदः प्रद्युम्नो अमितविक्रमः कालनेमिनः शौरिः शूरशूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशः हरिः कामदेवः कामपालः कामीकान्तः दुर्गागमः अनिर्देशवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्म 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 विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेज महोरगः महाक्रतुर्महायज्ञ महायज्ञो महाहविः स्तव्य स्तवप्रिय स्तोत्रम् सुतस्तोतारणप्रियः पूर्णः पुरायिता पुण्यः पुण्यकीर्तिर्नामयः मनोजवस्तीर्थकरो वसुरेखा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यश्रेष्ठः सन्निवासः सुयामुनः भूता वासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोधः परासितः विश्वमूर्तिर्महामूर्तिः दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिः शताननः एको नैकसवक्कम् एतत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचन्दनाङ्गदी वीरः विषमः शून्यो मृताशीरचरज्जलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकदृक् सुमेधा मेधजो धन्यः सत्यमेधाधराधरः तेजो वृषो द्युतिधरः सर्वसहस्रभृताम्बरः प्रग्रहो निग्रहो विग्रहो नैकशृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूहा चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्देवदेकपाः समावर्तो निवृतात्मा दुर्जयो दुर्विक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गः स्तुतन्तु स्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनः शृङ्गे जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरः महाहृदो महाकर्तो महाभूतो महानिधिः कुमधः कुन्दर कुन्दः पर्जन्यः पावनो निरः अमृतांशो अमृतवपु सर्वज्ञ सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजि शत्रुतापनः व्यग्रदोदुम्बरो अश्वत्थः चाणूरान्द्र विशूदनः सहस्राक्षी सप्तजिह्वा सप्तैदा सप्तवाहनः अमूर्तिरनवोचिञ्चो भयकृद्भयनाशनः अनुग्रहस्रुह त्रूषुलो गुणो महान् अदृता सदृता श्वासः प्राग्वंशो वंशवर्धनः भारवृत्तनीतो योगी योगीशः सर्वकामदः आश्रमणश्रमणक्षामः सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमितादमः अपराजितः सर्वसहो नियन्ता नियमो यमः सात्विवान् सात्विकः सच्चा सच्चधर्मपरायणः अभिप्रायः प्रियरोह प्रियकृत्प्रीतिवर्धनः विहाय सवितिर्ज्योतिः सुरुचिर्हुत विभुः रविर्विरोचन सूर्यः सवितारविरोचनः अनन्तो हुतभुक्ता सुखदो नैकदो व्रजः अनिर्विघ्नसला नर्षि लोकाधिष्ठानमद्भुतः सनातनतन्तमः कपिलव्ययः स्वस्तिदा स्वस्ति कृ स्वस्ति स्वस्ति भक् स्वस्ति दक्षिणः रौद्रकुण्डली चक्रे विक्रमोचितशासनः शब्दादिका शब्दसः शिश्र शर्वरीकरः अक्रूरः पेशरो दक्षो दक्षिणः क्षिम्णाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दृश्यदेह पुण्यो दुःस्वप्ननाशनः वीरः रक्षणस्तन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रैः जितमन्युर्भयापः चतुरस्रो कबीरात्मा विदशो व्यादिशो दिशः अनादि पूर्ववो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासा प्रजाधरः ऊर्ध्वस्पदाचारः प्राणदः प्रणवः प्रमाणं प्राणनिलयः प्राणधृत् प्राणजीवनः तत्त्वं तत्त्वविधेयात्मा जन्म मृत्युजरादिगः पूर्ववसस्तुरुस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्विश्वा यज्ञाङ्गो यज्ञवाहनः यज्ञकृत् यज्ञकृत् यज्ञमुख्यं अन्नमन्नादः यज्ञकृत् यज्ञमुख्यम् अन्नमन्नाद एव च आत्मा
ब्रह्मयोनि स्वयं जातो वैकानः सामगायनः देवकी नन्दनः स्रष्टा पापनाशनः शङ्खभृत् नन्दकी चक्रे शान्यधन्वा गदाधरः